वामन वामनावतारम् शक्रेण संयदि हदोबि बलिर्महात्मा शुक्रेण जीवितनुक्रदुवर्तितोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे स तव पुत्रार्तिदर्शनवशा ददिर्विषण्णा तं काश्यपं निजपदिं शरणं प्रपन्ना त्वत्पूजनं तदुदिदं हि पयोव्रदाख्यं सा द्वादशाहमजर त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमदेरमुष्याः श्यामश्चतुर्भुजवभुस्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासिहि सर्वत्र गोविन्दनामसङ्गकीर्तनं गोविन्द गोविन्द त्वं काश्यपे तपसि सन्निधत्तदानी प्राप्तोऽसि गर्भमदिदे प्रणुतो विधात्रा प्रासूदच प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्दा पुण्याश्रमं तमभिवर्षदि पुष्पवर्षैर्हर्षाकुले सुरकुले कृदतूर्यघोषे बध्वाञ्जलिं जय जये दिनुदप्पितृभ्यां त्वं तत्क्षणे पडुदमं बडुरूपमाताः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्दाम् तावत् प्रजापदिमुखैरुपनीय मौञ्जी दे दीप्यमान बपुरीशकृदाग्निकार्यस्त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण पावि महिमोचितगौरवं प्राग्व्यावृण्वदेव चलयन्नयासीः छत्रं परोष्मदिरणार्थमिवा दधानो दण्डं च दानवजनेष्विव सन्निधातुं तां नर्मदोत्तरतडे हयमेधशालामासे दुषि तव रुद्धनेत्रैः भास्वान् किमेष दहनो नु सनत्कुमारो योगी नु कोऽयमिति शुक्रमुखैशे आनीदमाशु प्रगुभिर्महसापि पूदैस्त्वां रम्यरूपमसुरपुलकावृदाङ्गः भक्त्या समेत्य परिणिज्य पादौ तत्तोऽयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजदया क्रदुभिर्द्विजेषु विश्वासदो नु दिदिजो दिदिजोऽपिलेभे यत्ते पदाम्बुगिरिशस्य शिरोऽभिलाळ्यम् सत्वं विभो गुरुपुरालय पालयेथाः सर्वत्र गोविन्द नाम गोविन्द गोविन्द